माङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तु ते। जवलो श्री वीरब्रह्मेंद्र स्वामी के, माता गोविंदमांबको जय, जय देवी के। हर नमः पार्वती पतये, हर हर महादेव। मांगल्य। ॐ यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च आयुर्कीर्तिं दधां ददुः। ब्राह्मणपौरुषे उद्धरेतु ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति। सौभाग्यं। तन्नहुरे सुहृदायतो माङ्गल्यं तन्तु नानेन लोकरक्षणहेतुना तन्ते भक्तान् सुभगे वन्दे। माङ्गल्यधारणमुहूर्तस्य मुहूर्तो अस्तु। एतस्य मुहूर्तकालेन सूर्यादिमानवानां ग्रहाणां ये ये ग्रहाः अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। सुमुहूर्ते सावधाना। श्री लक्ष्मीनारायण ध्यान सावधाना। सुमुहूर्ते सावधाना। शुभलग्ने सावधाना। अदादाः नमस्कार अक्षतान् समर्पयामि। ओम भद्रमातं देवी।